सुप्रभातकम्। श्रीकन्यकाम्बेति च वासवीति प्रसिद्धनाम्नि प्रतिभाविशाले त्वमादिशक्तेरवतारमूर्तिः श्रीकन्यकामानिनि सुप्रभातम्। त्रिमूर्तिभिः सेवितपादपद्मे नगाधिनाथस्य कुमारिकांशे श्रीभास्कराचार्यनुताङ्घ्रियुग्मे श्रीकन्यकामानिनि सुप्रभातम्। श्रीराजराजेश्वरि दिव्यरूपे त्वद्दर्शनार्थं बहवोऽपि लोकाः द्वारे वसन्ति त्वयि भक्तियुक्ता सकलार्यवर्याः त्वत्पादपद्माङ्कितचित्तयुक्ताः प्रातः स्मरेयुस्तव दिव्यगाथा श्रीकन्यकामानिनि सुप्रभातम्। दीपश्च धुञ्जम् सम्पादितं देवि तवार्चनार्थम् श्रीकन्यकामानिनि सुप्रभातम्। कर्पूरनीराजनवस्तुयुक्ताः वीणा विनोदाङ्कितरागरक्ताः स्वद्वारभूमौ निवसन्ति भक्ताः श्रीकन्यका प्रत्यूषकालोचितकर्मयुक्ताः सर्वे जनास्थावरजङ्गमाश्च श्रीकन्यकामानिनि सुप्रभातम्। कासारपद्मानि लसन्ति रागात् पीत्वा मरन्दं कमलान्तरस्थम् कुर्वन्ति झङ्काररुतं द्विरेफाः श्रीकन्यकामानिनि सुप्रभातम्। वेदैश्च वेदान्तवचः प्रबन्धैः स्तुवन्ति ते दर्शनमर्थयन्तः देह्यम्बिके दर्शनमाशु तेभ्यः श्रीकन्यकामानिनि सुप्रभातम्। गोदावरीमण्डलमण्डने त्वम् ज्येष्ठाचले नित्यनिवासयुक्ता रक्षसि वाञ्छितार्थैः श्रीकन्यकामानिनि सुप्रभातम्। योगि नियोजितास्त्रम् तस्य प्रयोक्त्री प्रथमा त्वमेव श्रीकन्यकामानिनि सुप्रभातम्। कौमाररूपे कुसुमार्यपुत्री सौम्ये विरूपाक्षसहोदरी त्वम् पूर्णेन्दुबिम्बोपमचारुवक्त्रा श्रीकन्यकामानिनि सुप्रभातम्। पूर्वार्जितः पुण्यवीयशीले आश्रित्य ब्रह्मांड भाण्डांचित कुक्षिमूले सृष्टिस्थिति प्रक्षय कार्यकर्त्री